श्रीगुरुभ्यो नमः। रामनामस्य महती महिमा अस्ति। यत् रामनाम कुत्रापि कदापि नेतुं शक्यते। रामनाम मोक्षमार्गः। रामस्य नाम्ना जगत् निरन्तरं वर्तते। सूर्यचन्द्राग्निवायुषु या शक्तिः वर्तते सा सर्वा रामनाम्नी। रामनाम अविनाशी। इदं नाम सदा स्थास्यति। अस्य वैभवः कदापि न्यूनः न भविष्यति, किन्तु दिने दिने वर्धते। रामनाम जपः सर्वसांसारिक क्लेशनाशकं, सर्वसुखं धनं च प्राप्नोति। तारकं नाम द्वे, एकः प्रणवः, द्वितीयं रमणम्। अयं संसारः समुद्रवत्, या नौका अस्य सागरं तर्तुं शक्नोति सः रामनाम। कलौ नामसङ्कीर्तनम् इत्युच्यते। अस्मिन् कलियुगे भगवतः नामजपः अतीव महत्त्वपूर्णः अस्ति। श्रीरामः भारतस्य श्रुतेः काव्यस्य च सारः अस्ति। एतत् सर्वं श्री हनुमत् लक्ष्मण भरत शत्रुघ्न सकल परिवार समेत श्री सीतारामचन्द्रार्पणमस्तु। एतां राममहिमां वयम् इदानीम् अस्माकं छात्रमुखतः गीतरूपेण शृणुमः। आञ्जनेय स्वामिकी प्राणमन्त्रम्, आञ्जनेय स्वामिकी प्राणमन्त्रम्।
प्रणाम